श्री आदित्य कवचम। ओम अस्य श्रीमद् आदित्य कवच स्तोत्र महामंत्रस्य याज्ञवल्क्यो महर्षिः अनुष्टुप् छन्दसि गृह्णीतिं बीजं सूर्य इति शक्तिः आदित्य इति कीलकं श्री सूर्यनारायण प्रीत्यर्थे जपे विनियोगः। ध्यानम् उदयाचलमागत्य वेदरूपमनामयम् तुष्टावपरया भक्त्या बालकिल्याद्विवर्तितम् देवासुरैः सदा वन्द्यं ग्रहस्य परिवेष्टितम् ध्यायन् स्तुवन् पठन् नाम यस्य सूर्यकवचं सदा गृणीः पातु शिरोदेशं सूर्यः फालं च पातु मे आदित्यो लोचने पातु श्रुति पातु प्रभाकरः घ्राणं पातु सदा भानुः अर्कः पातु मुखं तथा जिह्वां पातु जगन्नाथः कंठं पातु विभावसुः स्कंदौ ग्रहप्रतिः पातु भुजौ पातु प्रभाकरः अस्करः पातु हस्तौ हृदयं पातु भानुमान् मध्यं च पातु सप्ताश्वो नाभिं पातु नभो मणिः द्वादशात्मा कटिं पातु सविता पातु श्रीकृणी उरु पातु शूरश्रेष्ठो जानुनी पातु भास्करः जङ्घे पातु च मार्ताण्डो गलं पातु त्विषां ततिः पादौ बृन्द्रस्पदा पातु मित्रोऽपि सकलं वपुः वेदत्रयात्मक स्वामिने नारायण जगत्पते अयातयामं तं कश्चिदेदरूप प्रभाकरः स्तोत्रेणानेन सन्तुष्टो बालखिल्यादिभिर्वृतः साक्षाद् वेदमयो देवो रथारूढः समागतः तं दृष्ट्वा सहसोत्थाय दण्डवत् प्रणमन् भुवि कुदाञ्जलिपुटो भूत्वा सूर्यस्याग्रे स्थितः वेदमूर्तिमहाभागो ज्ञानदृष्टिविचार्य च ब्रह्मणा स्थापितं पूर्वं यातयाम विवर्जितं सत्त्वप्रधानं शुक्लाख्यं वेदरूपमनाययम् शब्दब्रह्ममयं वेदं सत्कर्म ब्रह्मवाचकं मुनिमध्यापयामास प्रथमं सविता स्वयं तेन प्रथमदत्तेन वेदेन परमेश्वरः याज्ञवल्क्यो मुनिश्रेष्ठः कृतकृत्यो भवत्तदा ऋङ्गादिशकलान् वेदान् ज्ञातवान् सूर्यसन्निधौ इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनं यः पठेत् शृणुयाद्वापि सर्वपापैः प्रमुच्यते वेदार्थज्ञानसम्पन्नस्य सूर्यलोकमवाप्नुयात् उदयाचलमागत्य वेदरूपमनामयम् तुष्टावपरया भक्त्या बालकिल्याद्विवर्तितम् देवासुरैः सदा वन्द्यं ग्रहस्य परिवेष्टितम् ध्यायन् स्तुवन् पठन् नाम यस्य सूर्यकवचं सदा गृणीः पातु शिरोदेशं सूर्यः फालं च पातु मे आदित्यो लोचने पातु श्रुति पातु प्रभाकरः घ्राणं पातु सदा भानुः
अर्कः पातु मुखं तथा जिह्वां पातु जगन्नाथः कंठं पातु विभावसुः स्कंदौ गृहप्रतिः पातु भुजौ पातु प्रभाकरः अस्करः पातु हस्तौ हृदयं पातु भानुमान् मध्यं च पातु सप्ताश्वो नाभिं पातु नभो मणिः द्वादशात्मा कटिं पातु सविता पातु श्रीकृणी उरु पातु शूरश्रेष्ठो जानुनी पातु भास्करः जङ्घे पातु च मार्ताण्डो गलं पातु त्विषां ततिः पादौ ब्रन्द्रस्पदा पातु मित्रोऽपि सकलं वपुः वेदत्रयात्मक स्वामिने नारायण जगत्पते अयातयामं तं कश्चिदेद रूप प्रभाकरः स्तोत्रेणानेन सन्तुष्टो बालखिल्यादिभिर्वृतः साक्षाद् वेदमयो देवो रथारूढः समागतः तं दृष्ट्वा सहसोत्थाय दण्डवत् प्रणमन् भुवि कुदाञ्जलिपुटो भूत्वा सूर्यस्याग्रे स्थितः वेदमूर्तिमहाभागो ज्ञानदृष्टिविचार्य च ब्रह्मणा स्थापितं पूर्वं यातयाम विवर्जितं सत्त्वप्रधानं शुक्लाख्यं वेदरूपमनाययम् शब्दब्रह्ममयं वेदं सत्कर्म ब्रह्मवाचकं मुनिमध्यापयामास प्रथमं सविता स्वयं तेन प्रथमदत्तेन वेदेन परमेश्वरः याज्ञवल्क्यो मुनिश्रेष्ठः कृतकृत्यो भवत्तदा ऋङ्गादिशकलान् वेदान् ज्ञातवान् सूर्यसन्निधौ इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनं यः पठेत् शृणुयाद्वापि सर्वपापैः प्रमुच्यते वेदार्थज्ञानसम्पन्नस्य सूर्यलोकमवाप्नुयात् उदयाचलमागत्य वेदरूपमनामयम् तुष्टाव परया भक्त्या बालकिल्यादिविवर्तितम् देवासुरैः सदा वन्द्यं ग्रहस्य परिवेष्टितम् ध्यायन् स्तुवन् पठन् नाम यस्य सूर्यकवचं सदा गृणीः पातु शिरोदेशं सूर्यः फालं च पातु मे आदित्यो लोचने पातु श्रुति पातु प्रभाकरः घ्राणं पातु सदा भानुः अर्कः पातु मुखं तथा जिह्वां पातु जगन्नाथः कंठं पातु विभावसुः स्कंदौ गृहप्रतिः पातु भुजौ पातु प्रभाकरः अस्करः पातु हस्तौ हृदयं पातु भानुमान् मध्यं च पातु सप्ताश्वो नाभिं पातु नभो मणिः द्वादशात्मा कटिं पातु सविता पातु श्रीकृणी उरु पातु शूरश्रेष्ठो जानुनी पातु भास्करः जङ्घे पातु च मार्ताण्डो गलं पातु त्विषां ततिः पादौ ब्रन्द्रस्पदा पातु मित्रोऽपि सकलं वपुः वेदत्रयात्मक स्वामिने नारायण जगत्पते अयातयामं तं
कश्चिदेद रूप प्रभाकरः स्तोत्रेणानेन सन्तुष्टो बालखिल्यादिभिर्वृतः साक्षाद् वेदमयो देवो रथारूढः समागतः तं दृष्ट्वा सहसोत्थाय दण्डवत् प्रणमन् भुवि कुदाञ्जलिपुटो भूत्वा सूर्यस्याग्रे स्थितः वेदमूर्तिमहाभागो ज्ञानदृष्टिविचार्य च ब्रह्मणा स्थापितं पूर्वं यातयाम विवर्जितं सत्त्वप्रधानं शुक्लाख्यं वेदरूपमनाययम् शब्दब्रह्ममयं वेदं सत्कर्म ब्रह्मवाचकं मुनिमध्यापयामास प्रथमं सविता स्वयं तेन प्रथमदत्तेन वेदेन परमेश्वरः याज्ञवल्क्यो मुनिश्रेष्ठः कृतकृत्यो भवत्तदा ऋङ्गादिशकलान् वेदान् ज्ञातवान् सूर्यसन्निधौ इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनं यः पठेत् शृणुयाद्वापि सर्वपापैः प्रमुच्यते वेदार्थज्ञानसम्पन्नस्य सूर्यलोकमवाप्नुयात् इति श्री स्कंदपुराणे गौरीखण्डे आदित्यकवचं सम्पूर्णम्।